भारतस्य ई वाणिज्य पारिस्थितिकी तंत्रे बृहद उन्नतेः पश्चादपि भारतस्य संपूर्ण खुदरा पारिस्थितिकी तंत्रे तस्य भागः अद्यापि तस्य विशालस्य भौतिक वाणिज्य उद्योगस्य विपरीतं अल्पमेव अस्ति। एतद् भागं लघुनगरेषु ग्राम्यक्षेत्रेषु च अधिकं न्यूनं भवति। अट्टङ्कः ई वाणिज्य मूल्य श्रृंखलायाः वर्तमानञ्च केन्द्रित संरचने निहितम् अस्ति, यत्र क्रेता विक्रेता च केवलं तेषु विशिष्टमञ्चेषु व्यवहारं कर्तुं शक्नुवन्ति येषु तौ द्वौ अपि सूचीकृतौ स्तः। एतत् उदाहरणेन अवगच्छामः। क्रेतुः किमपि आवश्यकं भवति, स्वस्य प्रिय एप् मध्ये प्रवेशं करोति, तत् द्रव्यम् अन्वेषयति, क्रेतुं च सीमित विकल्पान् अन्विष्यति। अधिक विकल्पान् अन्वेष्टुं तस्याः बहुविध एप्स् मध्ये जाले निबद्धं भवति, तथा एतावन्तः अन्ये विक्रेतारः सन्ति ये क्रेता उपयुञ्जते एप्स् मध्ये न उपलभ्यन्ते। ते च सम्भाव्यतया मूल्यस्य गुणवत्तायाः वितरणस्य च दृष्ट्या तस्याः उत्तम विकल्पान् प्रदातुं शक्नुवन्ति स्म, परन्तु हा तस्याः तान् आविष्कारस्य कोऽपि उपायः नास्ति। अपरे एकः विशिष्टः विक्रेता प्रायः सीमित संख्यायां एप्स् मध्ये स्वयमेव सूचीं करोति। अनुमानं कुरुत, अन्ये अपि कतिपयानि एप्स् सन्ति यस्मात् क्रेतारः तानि वस्तूनि आदेशयन्ति यत्र सः पञ्जीकृतः नास्ति। विक्रेतुः कृते एषः विशालः गम्यमानः अवसरः अस्ति। तदतिरिक्तं विक्रेता यस्मात् एप्स् विक्रयणं करोति तस्य नियम शर्तैः अपि बाध्यः भवति, तथा च वक्तुं नावश्यकता वर्तते यत् अधिकांश विक्रेतॄणां कृते स्वस्य मञ्चानां निर्माणं सम्भवं नास्ति, यतोहि सम्पूर्णम् ई वाणिज्य मूल्य श्रृंखलां स्थापयितुं जटिलं महत् च भवति। अस्य कारणात् कोटि कोटिः क्रेतारः विक्रेतारश्च विद्यमानस्य ई वाणिज्य प्रतिरूपे सम्मिलितुम् असमर्थाः सन्ति। ONDC अथवा ओपन नेटवर्क फॉर डिजिटल कॉमर्स इति भारत सर्वकार समर्थितः उपक्रमः अस्ति। एषः जाल आधारितः मुक्त प्रोटोकॉलः अस्ति। यः सर्वान् क्रेतान् जालपुटे सर्वैः विक्रेतृभिः सह संयोजयित्वा भारते ई वाणिज्य परिदृश्यं परिवर्तयिष्यति। एतत् एकस्य अन्तर्क्रियाशीलस्य प्रोटोकॉलस्य माध्यमेन भवति यत् ई वाणिज्य मूल्य श्रृंखलायाः विच्छेदनं कर्तुं शक्नोति। एतेन एकं एप् उपयुज्यमानं क्रेतारं भिन्न एप् मध्ये सूचीकृतेन विक्रेतुना सह व्यवहारं कर्तुं स्वतन्त्रतया समर्थं करिष्यति। यावत् एपद्वयं ONDC जालपुटे स्तः। ONDC इत्येतत् सदृशं यत् UPI डिजिटल देयता कृते कथं कार्यं करोति, यत्र प्रेषकस्य ग्राहकस्य च भिन्नाः भण्डकाः भवितुम् अर्हन्ति, तथा च भिन्न भिन्न एप्स् मध्ये भवितुम् अर्हन्ति, परन्तु तदपि व्यवहारः भवितुम् अर्हति। तथैव ONDC इत्यत्र क्रेता विक्रेता च भिन्न भिन्न एप्स् मध्ये भवितुम् अर्हन्ति, तथापि व्यवहारः भवितुम् अर्हति। ONDC इत्यस्य डिजाइनम् ई वाणिज्य उद्योगे अग्रिम बृहत् क्रान्तिम् आनेतुं कृतम् अस्ति। अवगच्छामः यत् एकः विशिष्टः क्रेता ONDC इत्यस्मात् कथं लाभं प्राप्स्यति। क्रेता गपशप विजेट एप IVR समाधानम् अथवा वेबसाइट मूलतः कस्यापि प्रकारस्य अनुप्रयोगस्य माध्यमेन जालपुटेन सह सम्बद्धा भवितुं अर्हति, वस्तुनः अन्वेषणं च कर्तुं शक्नोति। ONDC द्वारा बहु डोमेन रजिस्ट्री परीक्षणं करोति। अन्वेषित वस्तूनां श्रेणीनुसारं बहुसंख्यक विक्रेतृभ्यः एतत् अन्वेषणं प्रसारयति च। एते विक्रेतारः जालपुटे कस्मिन् अपि एप् मध्ये सूचीकृताः भवितुम् अर्हन्ति। अन्वेषण परिणामाः क्रेतारं चयनार्थं बहु विकल्पान् दर्शयन्ति। सा यत् अधिकं रोचते तत् चिनोति, ततः सा प्रसव विकल्पान् अन्विषयति। द्वारं तस्याः स्थानविवरणे सह विक्रेतुः च अनुरोधं सर्वेभ्यः रसद प्रदातृभ्यं प्रसारयति ये उभयस्थानेषु सेवां कुर्वन्ति। अन्वेषण परिणामाः तस्याः बहुविध प्रसव विकल्पान् दर्शयन्ति यस्मात् चयनं कर्तुं शक्नोति। सा विक्रेतृभ्यः चयनं कर्तुं शक्नोति ये स्वयं उत्पादान् वितरितुं शक्नुवन्ति अथवा अन्येभ्यः वितरण सेवा प्रदातृभ्यः अपि चयनं कर्तुं शक्नोति। सा उत्तमं विकल्पं चिनोति, ततः सा चेकआउट पृष्ठं गत्वा स्वस्य इष्टस्य भुक्तिविधिना भुक्तिं कर्तुं पूर्वं विवरणं पुष्टयति। सा व्यवहारं सम्पन्नं करोति, धनं च पक्षद्वयेन प्राप्यते। तत्सु स्पष्टम् आसीत् किम्? अन्यत् उदाहरणं पश्यामः, यत्र क्रेतुः बहुविधम् उत्पादं सेवां च आदेशयितुम् आवश्यकम् अस्ति। राजः कार्यार्थं केरल देशं गच्छति, अतः तस्य कतिपयानि सन्दुकानि, विमान टिकटानि, मूलभूत मलयालम भाषायाः पाठ्यक्रमः च क्रेतव्याः, होमस्टे अपि बुकं कर्तव्यम् अस्ति। ONDC विना तस्य न्यूनातिन्यूनं चतुरः भिन्न भिन्न एप्स सहितं एतत् कर्तव्यं स्यात्। ONDC इत्यनेन सह स्वस्य प्रियं कस्मिन् अपि एप् मध्ये प्रवेशं कृत्वा एतानि सर्वाणि एकस्मिन् चेकआउट अनुभवे आभरणं कर्तुं शक्नोति। अधुना पश्यामः यत् विक्रेतारः ONDC इत्यमातं कथं लाभं प्राप्युः इति। ONDC इत्यनेन विक्रेतारः सम्पूर्ण मूल्य श्रृंखलायाः न्यूनातिन्यून लाभस्य प्रवेशं प्राप्नुवन्ति। विक्रेतारः जालपुटे कस्यापि एप्लिकेशन इत्यस्य माध्यमेन एकवारमेव
तथैव पञ्जीकरणं कर्तव्यं भवति तथा च संजाले सर्वेषां अनुप्रयोगानां माध्यमेन सम्पूर्ण क्रेतु ब्रह्माण्डस्य कृते सुलभा भवितुम् अर्हति। ONDC इत्यत्र विक्रेतारः केषु नियमेषु कार्यं कर्तुम् इच्छन्ति इति चयनं कर्तुं शक्नुवन्ति। एतेषां सर्वेषां लाभानां कारणेन विक्रेतुः लाभः वर्धते। अद्यतनस्य मञ्चकेन्द्रित जगति विक्रेतारः मञ्चैः प्रदत्त विकल्पैः प्रतिस्थापनस्य संकटं सामनां कुर्वन्ति, यस्य कारणेन ते क्रेता ब्रह्माण्डं प्रति प्रवेशं नष्टं कुर्वन्ति। ONDC तु प्रतिस्थापनस्य एतत् जोखिमं निवारयति। विक्रेता अग्रिम विक्रेता एप गन्तुं शक्नोति, अतः कस्यापि क्रेतुः दृश्यतां न हास्यति। यस्मिन् सन्ति सर्वे क्रेतारः भवन्तं निरन्तरं द्रष्टुं शक्नुवन्ति। विक्रेतारः जाल व्यापीं प्रतिष्ठाम् अपि निर्वाहयितुं शक्नुवन्ति, यस्य अर्थः अस्ति यत् भिन्न विक्रेता अनुप्रयोगस्य माध्यमेन सम्मिलितस्य अपि भवतः प्रतिष्ठा अक्षुण्णा एव तिष्ठति। ONDC इत्यनेन सह विक्रेतारः स्वव्यापारस्य कार्यवाही योग्याः अन्वेषणं प्राप्तुं विक्रेता एप तः समृद्धं व्यापार वर्धन विश्लेषणम् अपि प्राप्नुयुः। एका प्रौद्योगिकी कम्पनी इति नाम्ना भवान् ONDC संजाले प्रौद्योगिकी प्रदातृ रूपेण स्वं सूचितं शक्नोति। तेन सह भवन्तः तत्क्षणमेव जालपुटे उपस्थितानाम् अन्येषां बहूनां एप्स समूहानां कृते आविष्कार योग्याः भवन्ति। एतत् उदाहरणेन अवगच्छामः। कथयतु यत् भवान् इमेज प्रोसेसिंग आधारितं कैटलॉग निर्माण उपकरणं निर्मितवान् अस्ति तथा च भवान् ONDC इत्यनेन सह स्वस्य प्रौद्योगिकी समाधानं सूचीबद्धं करोति। संजाले विक्रेता अनुप्रयोगाः भवतः प्रौद्योगिक्याः लाभं गृहीत्वा स्वविक्रेतृणां कृते सूचीपत्राणि निर्मातुं शक्नुवन्ति। विक्रेता केवलं उत्पादस्य चित्रं क्लिक् इति करोति, तदा द्रव्यं स्वयमेव बहुभाषासु चिह्नितं भवति। सः मूल्यनिर्धारण विवरणं योजयति, अन्येषाम् उत्पादानां कृते च एतां प्रक्रियां पुनः पुनः करोति यत् तत्क्षणमेव सूचीपत्रं निर्माति। एकः प्रौद्योगिकी प्रदाता इति नाम्ना एतेन भिन्न भिन्न संगति प्रतिमान द्वारा तत्क्षणं मुद्रीकरण अवसराः प्राप्यन्ते। किम् एषः भवतः विपण्यं गन्तुं रणनीति वर्धयितुं भवन्तः व्यवसायं किञ्चित् समये एव स्केल कर्तुं शक्तिशाली उपायः नास्ति? अतः भवन्तः कथं ONDC जालस्य भागः भवितुं शक्यते? एकः ई वाणिज्य क्रीडकः इति नाम्ना भवान् जालपुटे एकां बहवा वा भूमिकां स्वीकुर्वितुं शक्नोति, तस्य वर्धमानस्य व्याप्ते लाभस्य लाभं च लब्धुं शक्नोति। भवान् क्रेता अनुप्रयोग रूपेण सम्मिलितुं शक्नोति तथा च ONDC संजाले कस्यापि विक्रेतुः क्रयणार्थं स्वस्य अनुप्रयोगस्य उपयोगं कर्तुं स्वस्य क्रेता आधारं प्राप्तुं शक्नोति। भवान् विक्रेता अनुप्रयोग रूपेण सम्मिलितुं शक्नोति तथा च भवतां व्यापारिणः विक्रेतारश्च जालपुटे पूर्वमेव उपस्थितं विशालं क्रेताधारं प्राप्तुं शक्नुवन्ति। भवान् गेटवे इति रूपेण अपि सम्मिलितुं शक्नोति तथा च विशिष्टे डोमेन अथवा स्थाने क्रेता एप्स तः विक्रेता एप्स यावत् अन्वेषण प्रश्नान् प्रसारयितुं शक्नोति। अथवा भवान् प्रौद्योगिकी प्रदातृ रूपेण सम्मिलितः भवितुम् अर्हति तथा च भवतः प्रौद्योगिक्याः उपयोगं कर्तुं शक्नुवन्तः ई वाणिज्य क्रीडकानां बहूनां कृते तत्क्षणमेव सुलभाः भवितुम् अर्हन्ति। ONDC भारत सर्वकारस्य वाणिज्य मन्त्रालयस्य DPIIT इत्यस्य उपक्रमः अस्ति। जालस्य प्रबन्धनम् अलाभकारी कम्पनी द्वारा क्रियते, यस्य समर्थनम् राष्ट्रिय प्रतिष्ठित संस्थाभिः क्रियते। अस्य उपक्रमस्य मार्गदर्शनं दिग्गजैः निर्मितेन सल्लाहकार परिषद् द्वारा क्रियते। ONDC यथार्थतया मेड इन इंडिया डिजिटल क्रांति ही अस्ति। अनुभविना नेतृत्व दलेन चालिता अस्ति। ONDC विषये अधिकाधिकं सूचनां प्राप्तुं अस्माकं जालपुटे प्रवेशं कुर्वन्तु अथवा ईमेल द्वारा अस्मान् संपर्कयन्तु।